ज्योतिषैकेषाम् अपत्यन्ने सूत्रे प्राणस्य प्राणम् उत चक्षुषश्चक्षुश्रोत्रस्य श्रोत्रम् अन्नस्य अन्नं मनसो मनो ये विदुः इति श्रुतिः इदानीम् उपात्ता तत्र प्राणादयो वाक्यशेषाः इति सूत्रे पञ्चजनाः के पृष्ठे प्राणादयः इति उत्तरं दत्तं। प्राणस्य प्राणम् उक्ताः प्राणादयः इति उत्तरं दत्तं। कथं लभ्यते? वाक्यशेषात् लभ्यते इति। तत्र काण्डशाखायाम् अन्नस्य पाठः नास्ति। तर्हि प्राणादयः पञ्चजनाः इति कथं भवता वक्तुं शक्यते इति प्रश्नः। ज्योतिषैकेषाम् अपत्यन्ने इति सूत्रेण भगवान् बादरायणः अन्नशब्दः नास्ति चेत् षष्ठ्यन्तज्योतिषशब्देन पञ्चजनाः इन्द्रियाणि इति ज्ञायन्ते इत्युक्तम्। तेषां वाक्यशेषः प्रदर्शनार्थः इति। तेषां पञ्चजनानां वाक्यशेषः कश्चित् प्रदर्शितः किल, सः वाक्यशेषः प्रदर्शनार्थः। तत्र यानि इन्द्रियाणि निर्दिष्टानि तद्भिन्नान्यपि ग्राह्यानि, तद् प्रदर्शनार्थः इत्यस्य अर्थः। तत्र वाक्यशेषे काण्डशाखायाः वाक्यशेषे इन्द्रियाणि चत्वारि उक्तानि चेदपि पञ्चापि ग्रहीतुं शक्यन्ते इति। अत्र प्राणस्य प्राण इत्यत्र प्राणशब्देन स्पर्शनेन्द्रियम् उच्यते। वायोः स्पर्शनेन्द्रियस्य च सम्बन्धो वर्तते। स्पर्शनेन्द्रियस्य वायुसम्बन्धो वर्तते। मुख्यप्राणस्य ज्योतिषशब्देन प्रदर्शनं कर्तुं न शक्यते। मुख्यप्राणः वायुः ज्योतिः इति वक्तुं न शक्यते। कुतः? ज्योतिर्नाम प्रकाशकम्। इन्द्रियाणामेव प्रकाशकत्वं वर्तते। मुख्यप्राणस्य प्रकाशकत्वं वक्तुं न शक्यते। परन्तु मुख्यप्राणसम्बन्धिनः स्पर्शनेन्द्रियस्य प्रकाशकत्वं वक्तुं शक्यते, ज्योतिष्कं वक्तुं शक्यते। चक्षुषः इति चक्षुरिन्द्रियं, श्रोत्रस्य इति श्रोत्रेन्द्रियं। तर्हि किं जातं? त्रीणि इन्द्रियाणि जातानि। अन्नस्य इत्यनेन घ्राणरसनयोः तन्त्रेण उपादानं माध्यन्तरशाखायां। कथम्? अन्नशब्दोदिता पृथिवी। तैत्तिरीयादिषु अन्नशब्देन पृथिवी उच्यते किल। अन्नशब्दोदिता पृथिवी। पृथिवी सम्बन्धित्वात् घ्राणेन्द्रियम् अनेन दृश्यते। अद्यते अनेन अन्नमिति रसनेन्द्रियमपि दृश्यते। अन्नशब्देन घ्राणेन्द्रियं रसनेन्द्रियं च दृश्यते। जातं वा? तर्हि किं जातं? स्पर्शनेन्द्रियं, चक्षुरेन्द्रियं, श्रोत्रेन्द्रियं, घ्राणेन्द्रियं, रसनेन्द्रियं च इति पञ्चापि इन्द्रियाणि गृहीतानि। मनसः इति मनः एवञ्च घ्राणरसनयोः तन्त्रेण उपादानं कृतमिति पञ्चत्वसङ्ख्यायापि विरोधः नास्ति। सम्यक् पश्यतु। पञ्च इन्द्रियाणि उक्तानि। पञ्च इन्द्रियाणि इत्यत्र कानि ग्राह्याणि? चक्षुः, श्रोत्रं, स्पर्शनेन्द्रियं, रसनेन्द्रियं, घ्राणेन्द्रियरसनेन्द्रिये मनश्च। मनसो ये मनोविदुः इत्यस्ति किल, मनः अपि तेन साकं मिलित्वा पञ्चत्वं। घ्राणरसनयोः तन्त्रेण उपादानात् पञ्चत्वसङ्ख्यायाः उत्पत्तिः, अन्यथा षट्त्वं स्यात्। तदेवं यस्मिन् पञ्चजनाः
तदेव तत्र उपादयति प्रकाशकानि मनःपर्यन्तानि इन्द्रियाणि पञ्चजनशब्दनिर्दिष्टानि तदविरोधाय घ्राणरसनयोः तन्त्रेण उपादानं तदविरोधाय पञ्चत्वसंख्यायाः अविरोधाय उपात्तायाः पञ्चत्वसंख्यायाः अविरोधाय इति वक्तव्यम्। तदेवं यस्मिन् पञ्चजनाः आकाशश्च प्रतिष्ठितः इति पञ्चजनशब्दनिर्दिष्टानि इन्द्रियाणि आकाशशब्दप्रदर्शितानि महाभूतानि च ब्रह्मणि प्रतिष्ठितानि इति सर्वतत्त्वानां ब्रह्माश्रयत्वप्रतिपादनात् न तन्त्रसिद्ध पञ्चविंशतितत्त्वप्रसङ्गः। यस्मिन् पञ्चजनाः आकाशश्च प्रतिष्ठितः इति पञ्चजनशब्दनिर्दिष्टानि इन्द्रियाणि आकाशशब्दप्रदर्शितानि महाभूतानि च ब्रह्मणि प्रतिष्ठितानि इति कथनेन सर्वतत्त्वानां ब्रह्माश्रितत्वम् उक्तम् इति तन्त्रसिद्ध पञ्चविंशतितत्त्वप्रसङ्गः नास्ति। अतः सर्वत्र वेदान्ते संख्योपसंग्रहे वा तदभावे वा काबिलतन्त्रसिद्धतत्त्वप्रतीतिः नास्ति। अभिशब्दः सूत्रे वर्तते तदनुरोधेन एवम् उक्तमस्ति। तन्देवा ज्योतिषां ज्योतिः इत्यस्ति किल तत्र ज्योतिषाम् इत्यत्र इन्द्रियाणि उच्यन्ते इति अत्र विशेषः उक्तः वर्तते। इयं श्रुतिः मधु अधिकरणेपि उपात्ता वर्तते। तन्देवा ज्योतिषां ज्योतिः आयुर्भोपासते अमृतम्। अतः सम्यक् अत्र स्थापनीयः कारणत्वेन च आकाशादिषु यथा व्यपदिष्टोक्ते सः प्रधानकारणवादी पुनः प्रत्योदिष्टते। भवता किम् उक्तम् यस्मिन् पञ्चजनाः आकाशश्च प्रतिष्ठितः इत्यत्र यस्मिन् पञ्चजनाः आकाशश्च प्रतिष्ठितः इत्यत्र ब्रह्माश्रयत्वं सर्वतत्त्वानाम् उक्तम् इत्युक्तम्। ज्ञातं वा? ब्रह्माश्रयत्वं सर्वतत्त्वानाम् उक्तम् इति भवता उक्तम्। परन्तु प्रधानस्य स्वातन्त्र्येण कारणत्वं प्रतीयते इति प्रश्नः क्रियते। प्रधानस्य स्वातन्त्र्येण कारणत्वं प्रतीयते इति प्रश्नः क्रियते। तर्हि भवता कथं ब्रह्मैव कारणम् इति वक्तुं शक्यते? सत्यं कासुचित् शाखासु ब्रह्मकारणकत्वं प्रतीयेत। तथापि कासुचित् शाखासु अव्याकृतस्य प्रधानस्यैव साक्षात्कारणत्वं प्रतीयते। अतः ब्रह्मैव कारणम् इति निर्णयितुं न शक्यते इति अस्मिन् अधिकरणे शङ्का। न वेदान्तेषु एकस्मात् सृष्टिराम्नायते इति प्रत्यवस्थानम्। इति जगतः ब्रह्मैकारणकत्वं न युज्यते वक्तुं तथा हि सदैव सौम्येदमग्र आसीत् इति सत्पूर्विका सृष्टिः आम्नायते। सदैव सौम्येदमग्र आसीत् एकमेवाद्वितीयम् इत्यस्ति। तत्र सत्पूर्विका सृष्टिः आम्नायते। सत्पूर्विका सृष्टिः आम्नायते। अन्यत्र असत्पूर्विका सृष्टिः असद्वायवे इदमग्र आसीत् इत्यत्र असत्पूर्विका सृष्टिः आम्नायते। अन्यत्र असदेव इदमग्र आसीत् तदासीत् तत् समभवत् असदेवेदमग्र आसीत् इत्युक्त्वा तत् सदासीत् तत् समभवति इति उक्तमस्ति। कुत्रचित् सतः उत्पत्तिरुक्ता, कुत्रचित् असतः उत्पत्तिरुक्ता, कुत्रचित् असतः सतः उत्पत्तिरुक्ता। अतः वेदान्तेषु सृष्टु व्यवस्थितिः नास्ति इति प्रश्नः।
तत्र सृष्टुः व्यवस्थितिः नास्ति चेत् ब्रह्मैककारणकत्वम् अस्माभिः व्यवस्थापयितुं न शक्यम्। ज्ञातं वा? अतः वेदान्तेषु सृष्टुः अव्यवस्थितेः जगतः ब्रह्मैककारणकत्वं न निश्चेतुं शक्यम्, प्रत्युत प्रधानकारणत्वमेव निश्चेतुं शक्यम्। पश्यतु तद्धेदं तर्हि अव्याकृतमासीदिति अव्याकृते प्रधाने जगतः प्रलयमध्याय तन्नामरूपाभ्यां व्याक्रियत इति अव्याकृतादेव जगतः सृष्टिः अभिधीयते। तत्र पश्यतु तद्धेदं तर्हि अव्याकृतमासीत् तद् इदं तर्हि तदानीम् अव्याकृतमासीत् इति अव्याकृतं प्रधानं प्रलयस्थानम् इत्युक्तम्। तदनन्तरं तद् नामरूपाभ्यां व्याक्रियत इति तद् नामरूपाभ्यां व्याक्रियत तत् नामरूपाभ्यां व्याक्रियत इति कर्मकर्तृप्रयोगः वा? घटः स्वयमेव घटः स्वयमेव क्रियते, घटः स्वयमेव क्रियते प्रधानं स्वयमेव नामरूपाभ्यां व्याक्रियत इति अव्याकृते प्रधाने प्रलयम् अभिधाय तद् नामरूपाभ्यां व्याक्रियत इति अव्याकृतादेव जगतः सृष्टिः अभिधीयते। अव्याकृतं हि अव्यक्तम्, अव्याकृतं किं भवति? अव्यक्तं भवति। नामरूपाभ्यां न व्याक्रियते न व्यज्यते इत्यर्थः। नामरूपाभ्याम् अव्याकृतम् अव्यक्तं न व्यज्यते, नामरूपाभ्यां न व्यज्यते इत्यर्थः। ज्ञातं वा? अव्यक्तं प्रधानमेव, अव्यक्तं किं? प्रधानमेव भवति। अव्यक्तं किं भवति? प्रधानमेव भवति। अस्य च स्वरूपनित्यत्वेन परिणामाश्रयत्वेन च जगत्कारणत्ववाक्यगतौ सहसच्छब्दौ ब्रह्मणीव अस्मिन् न विरोत्स्येते। एवम् अव्याकृतकारणत्वे निश्चिते सति ईक्षणादयः कारणगताः सृष्टि औन्मुख्याभिप्रायेण योजयितव्या। ब्रह्म आत्मशब्दावपि बृहत्त्वव्यापित्वाभ्यां प्रधाने एव वर्तते। अतः स्मृतिन्यायप्रसिद्धं प्रधानमेव जगत्कारणं वेदान्तवाक्यैः प्रतिपाद्यते। तत्र इदं प्रधानं स्वरूपतः नित्यं, परिणाम आश्रयः। अतः जगत्कारणवादी वाक्यगतौ सदसच्छब्दौ ब्रह्मणीव अस्मिन् न विरोत्स्येते। अव्याकृत कारणत्वपक्षे अव्यवस्थितिः न भवति इति उच्यते। पश्यतु, एकत्र सत्कारणत्वम् उच्यते, अपरत्र असत्कारणत्वम् उच्यते, ब्रह्मकारणत्वम् उच्यते, आत्मकारणत्वम् उच्यते। आत्मा वा इदमेक एव निरासीत्। एवञ्च अव्यवस्थितिर्भवति इत्युक्त्वा पूर्वपक्षी प्रधानकारणत्वेव अत्र उच्यते, व्यवस्थितिर्भवति कथं वदति? परस्परविरोधः भवति किल पूर्वपक्षे एव इति चेत् तत्र विरोधं स एव वारयति। पश्यतु, अव्याकृतं कारणमिति उच्यते चेत् अव्याकृतं कारणमिति ज्ञायते चेत् तदनुरोधेन सर्वमपि अस्माभिः योजयितुं शक्यते। सत् नाम नित्यम् इत्यर्थः। स्वरूपनित्यत्वं तत्र अस्ति, परिणामाश्रयत्वेन असत्त्वमस्ति, तत्तु नास्ति न सन्देहः। नाशिद्रव्ये उपादितं श्रीविष्णुपुराणवाक्यं जिज्ञासाधिकरणे उपात्तं किल। तत् किं भवति? परिणामास्पदत्वम् असत्त्वम्, परिणामास्पदत्वाभावः सत्त्वम्, अस्तित्वम्। आत्मनः अस्तित्वं तद्भिन्नस्य नास्तित्वम् उक्तं तत्।
यच्चान्यथात्वं विजयाति भूयः तत्र प्रकृतेस्तावत् उभयोऽपि सम्भवति इति अत्र उच्यते। अवस्थाभेदेन सत्त्वम् असत्त्वं च भवति। स्वरूपतः नित्यत्वात् सत्त्वं परिणाम आस्पदत्वात् असत्त्वम् इति। एवञ्च ब्रह्मणीव अस्मिन् न विरोत्स्यते। ब्रह्मणि विरोधः वर्तते। ब्रह्मणि सत्त्वम् असत्त्वं च कथं वक्तुं शक्यम्? ब्रह्म सत् असत् च कथं भवितुमर्हति? तत्र कश्चित् प्रश्नः। ब्रह्मणीव वैधर्म्यदृष्टान्तः। ब्रह्मणि यथा विरोधः वर्तते यथा अत्र विरोधः नास्ति। श्रुतप्रकाशेन प्रश्नः कृतः, भोः अव्याकृतमेव कारणमित्युच्यते चेत् तर्हि पश्यन् चक्षुः इति उपरि तत्र चेतनधर्माः उक्ताः सन्ति। विरोधः भवति खलु चेत् उपक्रमनिरोधेन सर्वं नेतव्यम्। सर्वत्रापि गौणत्वम् अस्माभिः वक्तुं शक्यते किल उपक्रमानुरोधेन। वृष्टिप्रतीक्षाः शालायाः इत्यादि दृष्टान्तः उक्तः। एवं प्रकरणान्तरेष्वपि ईक्षणोक्तेः धर्मिवाचि पदनिर्देशपूर्वकत्वात् धर्मवाचिपदानां सर्वशाखाप्रत्ययन्यायेन अव्याकृतशब्दतुल्यार्थत्वात् तद्गता ईक्षणादयः सृष्टि औन्मुख्याभिप्रायाः इति श्रुतप्रकाशितः। एवम् अव्याकृतकारणत्वे निश्चिते सति ईक्षणादयः कारणगताः सृष्टि औन्मुख्याभिप्रायेण योजयितव्याः इति भाष्यम्। तत्र ब्रह्मशब्दः वर्तते, आत्मशब्दः वर्तते किल शाखान्तरे। तत्कथं सङ्गच्छते इति चेत् बृहत्त्वव्यापित्वाभ्यां प्रधाने एव वर्तते। वर्तेते स्यात्। वर्तेते इति किल अत्र वर्तते अस्ति। ब्रह्मशब्दः आत्मशब्दश्च कथं सङ्गच्छेते इति चेत् बृहत्वात् प्रधानस्य व्यापित्वात् प्रधानस्य ब्रह्मशब्देन आत्मशब्देन च अभिधानं सङ्गच्छते। अतः स्मृतिन्यायप्रसिद्धं प्रधानमेव जगत्कारणं वेदान्तवाक्ये प्रतिपाद्यते इति प्राप्ते प्रचक्ष्महे कारणत्वेन च आकाशादिषु यथा व्यपदिष्टोक्तेः। कारणत्वेन च आकाशादिषु इत्यस्ति किल। आकाशादिषु कारणत्वेन यथा व्यपदिष्टस्य उक्तेः इति। अत्र आकाशादिषु इत्यस्य आकाशादि निरूपितत्वमर्थः। आकाशादिनिरूपितकारणत्वेन यथा व्यपदिष्टस्य उक्तेः इति अर्थवर्णनं तु सुकरम्। परन्तु ग्रन्थान्तरे आकाशादिपदचिह्नितेषु वाक्येषु इति अस्ति इति स्मर्यते। दीपे वा कुत्रचित् भवतु अत्र भाष्ये एवमेव वर्तते। शब्दः तु शब्दार्थे पूर्वपक्षव्यावृत्यर्थः तु शब्दः सर्वज्ञ सर्वेश्वर सत्यसङ्कल्पात् निरस्तनिखिलः दोषगन्धात् परस्मात् ब्रह्मण एव जगदुत्पद्यते इति निश्चेतुं शक्यते। अत्र निश्चेतुं न शक्यते इति पूर्वपक्षः, निश्चेतुं शक्यते इति सिद्धान्तः। निश्चेतुं शक्यते इति सिद्धान्तः सर्वज्ञात् सर्वेश्वरात् सत्यसङ्कल्पात् निरस्तनिखिलदोषगन्धात् परस्मात् ब्रह्मण एव जगदुत्पद्यते इति निश्चेतुं शक्यते। ज्ञातं वा? किम् अत्र विवक्षितम्? किमत्र विवक्षितम् चेत्
परस्मात् ब्रह्मण एव जगत्सृष्टिः इति निश्चेतुं शक्यते इति सारः। परन्तु एतानि विशेषणानि कुतः भगवता कृतानि चेत् एतानि विशेषणानि अत्र कुर्वता निर्दिशता भगवता प्रधानस्य सर्वात्मना असम्भवः प्रतिपाद्यते। बृहत्त्वं सम्भवति, आत्मत्वं सम्भवति इति भवता कथञ्चित् उच्यते चेदपि सर्वज्ञत्वं, सर्वेश्वरत्वं, सत्यसङ्कल्पत्वं, निरस्तनिखिलदोषगन्धत्वं, परब्रह्मत्वं, परब्रह्मत्वं तावत् अस्य नास्ति किल। तत्र उक्तम् अक्षरादि तत्र अदृश्यत्वादिगुणकाधिकरणे तत्र अतएव शास्त्रे परं ब्रह्मेति उच्यते इति पूर्वपक्षे उक्तम्। ब्रह्मशब्दस्तु प्रकृतापि भवति पूर्वपक्षी उक्तवान्। अतएव शास्त्रे ब्रह्मणा निर्देशार्थं परशब्दः उच्यते इति। एतत् सर्वं तत्र पुष्टीकरोति जगत्सृष्टिः ब्रह्मकर्तृका इति। अत्र हेतुः उच्यते आकाशादिषु इति। व्यपदिष्टस्य यथा व्यपदिष्ट इति अस्ति किल, श्रुतौ व्यपदिष्टमिति शङ्का व्यावृत्तिर्भवति। यथा व्यपदिष्टस्य उक्ते अस्मिन् अधिकरणे अयं विशेषः। सूत्रकारः तदा तदा स्वकीय सूत्रमेव प्रमाणीकरोति। तदुक्तम् अल्पश्रुते चेत् तदुक्तम् इति तत्र वदति। इदं न नूतनं, परन्तु व्यपदेशशब्देन स्वकीयसूत्रमेव अत्र प्रतिपादयति। जन्माद्यस्य यतः इत्येव वादिषु प्रतिपादितं ब्रह्म यथा व्यपदिष्टम् इत्युच्यते इति। श्रुत्यन्तरेषु यथा व्यपदिष्टं तथा इहापि उक्ते इति शाङ्करव्याख्यानम्। श्रुत्यन्तरेषु यथा व्यपदिष्टं तथा अत्रापि उक्तेः इति। तदयुक्तं श्रुत्यन्तरेष्वपि प्रधानमेव उक्तं स्यात् इत्युक्ते किम् उत्तरम्? श्रुत्यन्तरेष्वपि प्रधानमेव उक्तम् इति चेत् किम् उत्तरम् चेत् तेषु परब्रह्मणा परमकारणत्वेन प्रतिपादितत्वं प्राचीनन्यायैः समर्थितमिति वक्तव्यम्। तर्हि पूर्वप्रतिपादितप्रकारस्य कारणस्य इहापि प्रतिपादितत्वं हेतुतया वर्णनीयम्। सम्यक् ज्ञातव्यमत्र शाङ्करव्याख्यानं कुतः युक्तम् इति चेत् श्रुत्यन्तरेषु प्रधानमेव उक्तं स्यात् इति कश्चित् वदति चेत् किम् उत्तरम्? न प्राचीनन्याये तत्र प्रधानकारणत्वनिरासः कृतः श्रुत्यन्तरेषु इति चेत् तर्हि न्यायेन किल समर्थनं कृतमस्ति, तर्हि न्यायः एव शरणीकरणीयः। तर्हि पूर्वप्रतिपादितप्रकारस्य कारणस्य इहापि प्रतिपादितत्वं हेतुतया वर्णनीयम्। अतः कक्ष्यान्तरसापेक्ष, कक्ष्यान्तरं नाम एका युक्तिः उच्यते चेत् युक्त्यन्तरसापेक्षता वर्तते चेत् तद् युक्त्यन्तरं कोट्यन्तरं कक्ष्यान्तरमिति उच्यते। कोट्यन्तरसापेक्षयुक्तिप्रतिपादकत्वादपि प्रथमतः निरपेक्षहेतुप्रतिपादकत्वमे युज्यते इति शुक्लप्रकाशिकायाम् अत्र उक्तं वर्तते। अतः यतः व्यपदिष्टस्य उक्तेः जन्माद्यस्यतः इत्येव वादिषु प्रतिपादितं ब्रह्म यथा व्यपदिष्टमित्युच्यते तस्य एकस्यैव आकाशादिषु कारणत्वेन उक्तेः इति। अत्र शुक्लप्रकाशिकायां तत्र अयोगव्यवच्छेदः किल अत्र भवता क्रियते। अन्ययोगव्यवच्छेदपादे कथं सङ्गतिः अस्ति? इयं त्रिपादी अन्ययोगव्यवच्छेदपरा, तत्र अयोगव्यवच्छेदस्य कथं प्रसक्तिः?
इदानीं किं भवता उक्तं जगत्कारणत्वं प्रधानस्य न भवति जगत्कारणत्वं ब्रह्मण एव भवति इति किल निश्चेतुं शक्यते जगत्कारणत्वं ब्रह्मण एवेति निश्चेतुं शक्यते इति उच्यते चेत् पादसङ्गतिः कथं भवति इति चेत् सत्यं त्रिपाद्यारम्भे तस्याः त्रिपाद्याः अन्ययोगव्यवच्छेदपरत्वाभिधानं प्रायिकत्वाभिप्रायं मन्तव्यम् इति श्रुतप्रकाशिका प्रधानप्रतिपादने छायानुसारि वाक्यविचारस्य पादसङ्गत्यभावात् अतः अत्रैव निरूप्यत्वे सति पूर्वपक्षयुक्तिवशात् अयोगव्यवच्छेद निषेध फलित कारणवाक्यानां ब्रह्मपरत्वे अनुपन्ने सति पूर्वपक्षिणापि वेदप्रामाण्यम् अभ्युपगच्छत तेषाम् आनर्थक्यपरिहाराय कस्यचित् अर्थस्य प्रतिपादकत्वे अवश्याभ्युपगन्तव्ये सति प्रधानपरत्वे च समञ्जसे अर्धजरतीयप्रसङ्गपरिहाराय ईक्षणादि अमुख्यत्वे च न्याय्ये सति प्रधानातिरिक्त कारणसद्भाव अनुपत्तेः अत्र पूर्वपक्षिमतेपि पूर्वपक्षी अपि वेदप्रामाण्यं स्वीकरोति तेन किं कर्तव्यं प्रधानकारणत्वं समर्थनीयं प्रधानकारणत्वसमर्थनाय कानिचित् वाक्यानि गौणानि नेयानि तेनापि गौणानि नेयानि तत्र अयम् आशयः फलितः सिद्धान्तः अन्ययोगव्यवच्छेदपरत्वं प्रायिकम् इदं मनसि धर्तव्यम् अस्मिन् अधिकरणे एतादृशप्रमेयाः सन्ति यद्यपि इदम् अधिकरणम् अत्यन्तं लघु परन्तु एतादृशप्रमेयाः सर्वैरपि उच्यन्ते तत्र दीपे सप्तमी स्वारस्येन आकाशादिपदचिह्नितेषु वाक्येषु इत्युक्तम् अत्र अर्थस्वारस्येन व्याख्यानं कृतं सप्तमी स्वारस्येन आकाशादिपदचिह्नितेषु वाक्येषु तत्र कारणवाक्ये आकाश शब्दः वर्तते किल अस्य लोकस्य का गतिः आकाशदिवोवाच सर्वाणि वायुमानि भूतानि आकाशादेव समुत्पद्यन्ते तत्र आकाशपदचिह्नितं वाक्यं सत्पदचिह्नितं वाक्यम् असत्पदचिह्नितं वाक्यं ब्रह्मपदचिह्नितं वाक्यम् एवञ्च आकाशादिषु आकाशादिपदचिह्नितेषु वाक्येषु कारणत्वेन यथा निर्दिष्टस्य उक्ते इति व्याख्यानं शब्दस्वारस्य अनुगुणम् अत्र स्वारस्यमस्ति ईक्षते नाशब्दम् इत्यत्र शब्दस्वारस्यानुरोधेन भाष्यं प्रवृत्तम् अर्थस्वारस्यम् अनुसृत्य दीपः प्रवृत्तः अत्र तावत् विपरीतक्रमः अर्थस्वारस्यं भाष्ये अनुसृतं शब्दस्वारस्यं दीपे अनुसृतं तत् कथं सङ्गच्छते इति चेत् उभयं भाष्यकारस्यैव इति कृत्वा नाम ग्रन्थद्वयमपि भाष्यकारी इति कृत्वा शब्दस्वारस्यम् अर्थस्वारस्यं वा यथायथं तत्र तैः स्थापयितुं शक्यते सर्वज्ञत्वादि विशिष्टत्वेन जन्माद्यस्य यथा इत्येव मनुषु प्रतिपादितं ब्रह्म यथाव्यपदिष्टम् इत्युच्यते तस्य एकस्यैव आकाशादिषु कारणत्वेन उक्ते तस्माद्वा एतस्माद् आत्मनाकाशसम्भूतः तत्तेजो सृजति इत्यादिषु सर्वज्ञं ब्रह्मैव कारणत्वेन उच्यते तथा हि सत्यं ज्ञानवन्तं ब्रह्म सोऽश्नुते सर्वान् कामान् सह ब्रह्मणा विपश्चिता इति प्रकृतं विपश्चिदेव ब्रह्म तस्माद्वा एतस्मादिति परामृश्यते तथैव तदैक्षत बहुस्यां
इति निर्दिष्टं सर्वज्ञं ब्रह्मैव सर्वज्ञं ब्रह्मैव इति ब्रह्मैव सर्वज्ञं ब्रह्मैव तत्तेजोसुजत इति परामर्श्यते। एवं सर्वत्र सृष्टिवाक्येषु द्रष्टव्यम्। अतः ब्रह्मैव कारणं जगदिति निश्चीयते। अत्र प्रश्नः क्रियते, ननु असद्वा इदमग्र आसीत् इति असदेव कारणत्वेन व्यपदिश्यते, तत् कथं सर्वज्ञस्य सत्यसङ्कल्पस्य ब्रह्मणः एव कारणत्वं निश्चीयते इति प्रश्नः। सतः कारणत्वम् उच्यते चेत् चिन्ता नास्ति, ब्रह्म तत् भवति। ब्रह्म असत् तु न भवति किल, इति चेत् समाकर्षात् इदं ज्ञातव्यम्। अस्मिन्नेव सूत्रे असच्छब्देनापि ब्रह्म उच्यते इति उच्यते। तुच्छानीकादिशब्दाः इति प्रथमपराग्रे सर्वेपि शब्दाः ब्रह्मपराः इति तव पक्षे कथं वक्तुं शक्यते इति प्रश्ने एवं समाहितं। तुच्छालीकादिशब्दाः अपि केनचित् आकारेण भगवत्परा एव। भगवता असत्त्वं तु वर्तते एव। सृष्टेः प्राक्काले नामरूपविभाग अभावरूप असत्त्वं वर्तते। अतः असच्छब्देन भगवतः प्रतिपादनं युज्यते इति तत्र उक्तमस्ति। तस्य मूलमिदमेव सूत्रं भाष्यम्। असद्वा इदमग्र आसीत् यत्रापि विपश्चिदानन्दमयं सत्यसङ्कल्पं ब्रह्मैव समाश्रिष्यते। कथं? तस्माद्वा एतस्माद् विज्ञानमयः अन्योन्तरात्मा आनन्दमयः सोकामयत बहुस्यां प्रजायेति इदं सर्वमसृजता इदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सत्यत्यच्चा भवति इत्यादिना ब्राह्मणेन आनन्दमयं ब्रह्म सत्यसङ्कल्पं सर्वस्य स्रष्टृ सर्वानुप्रवेशेन सर्वात्मभूतम् अभिधाय अयमर्थः असद्वा इदमग्र आसीत् इत्यत्रापि आनन्दमयं विपश्चित् सत्यसङ्कल्पं ब्रह्मैव समादृश्यते। असद्वा इदमग्र आसीत् इति वाक्यं तैत्तिरीये वर्तते। तत्रापि पूर्वोक्तः आनन्दमयः एव परामृश्यते। असन्नेव स भवति असद्ब्रह्मेति वेद चेत् अस्ति ब्रह्मेति चेद्वेद इत्यत्र ब्रह्म वर्तते। तद्ब्रह्म समादृश्यते। सत्यसङ्कल्पं वस्तु समादृश्यते। सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चिता इत्यत्र उक्तः विपश्चित् समादृश्यते। तदेव तत्र वदति कथम् इति चेत् तस्माद्वा एतस्माद् विज्ञानमयात् अन्योन्तरात्मा आनन्दमयः इति आनन्दमयः उक्तः। सोकामयते इति स एव आनन्दमयः बहुस्यां प्रजायेय इति परामृष्टः। इदं सर्वमसृजता इदं किञ्च तत्सृष्ट्वा तदेवानुप्राविशत् तदनुप्रविश्य सत्यत्यच्चा भवति इति स एव उक्तः। अनन्तरं तत्र तेन किं जातम्? इदम् आनन्दमयं ब्रह्म सत्यसङ्कल्पं सर्वस्य स्रष्टृ सर्वानुप्रवेशेन सर्वात्मभूतम् अभिधाय तदप्येष श्लोको भवति इति उक्तस्य अर्थस्य सर्वस्य साक्षित्वेन उदाहृतोऽयं श्लोकः। सर्वस्य साक्षित्वेन उदाहृतः अयं श्लोकः उक्तस्य सर्वस्य अर्थस्य साक्षित्वेन। असद्वा इदमग्र आसीत् तथा उत्तरत्र भीषास्मात् वातपोदे इत्यादिना तदेव ब्रह्म समादृश्य सर्वनिरूपितप्रशासितत्वं निरतिशय आनन्दत्वादिकं तत्र उक्तमस्ति। अतः असद्वा इति मध्ये वर्तमानः अयं मन्त्रः तद्विषयः एव आनन्दमय ब्रह्मविषयः एव। तर्हि कथम् असत्त्वम् इति चेत् तदानीं नामरूपविभागभावेन तत्सम्बन्धितया अस्तित्वाभावात् नामरूपविभागे सति अस्तित्वव्यपदेशः वर्तते। नामरूपविभागविशिष्टत्वरूप अस्तित्वं तत्र नास्ति। ब्रह्मैव असच्छब्देन उच्यते।
असदेवेदमग्र आसीत् इति छान्दोग्ये वर्तते। तत्र कथं निर्वाहः इति चेत् एवमेव निर्वाहः। असदेवमग्र आसीत् इत्यत्रापि नामरूपविभागरहितम् आसीत् इत्येव अर्थः। तत्र पूर्वपक्षिणा उक्तं तद्धेदं तर्हि अव्याकृतमासीत् इत्यत्र प्रधानमेव जगत्कारणत्वेन अभिधीयते इति। कदा पूर्वसूत्रस्य वर्णने पूर्वपक्षे उक्तं तस्य अर्थः तत्र समाधानम् उच्यते। तद्धेदं तर्हि अव्याकृतम् इत्यत्र किञ्चित् पश्यन्तु। अव्याकृतशब्देन ब्रह्म नोच्यते साक्षात्। असच्छब्देन यथा वा ब्रह्म साक्षात् उच्यते तद्वत् अव्याकृतशब्देन ब्रह्म साक्षात् नोच्यते। अव्याकृतशरीरं ब्रह्म उच्यते। स एष इह प्रविष्टः आनखाग्रेभ्यः पश्यन् चक्षुः शृण्वन् श्रोत्रं मन्वानो मनः आत्मेत्येव उपासीत इति श्रुतिः। तत्र स एष इह प्रविष्टः आनखाग्रेभ्यः शरीरे अन्तर्यामित्वेन सः वर्तते। पश्यन् चक्षुः सः चक्षुषः अधिष्ठाता वर्तते। स एव चक्षुर्भवति दृष्टृत्वात्, स एव श्रोत्रं भवति श्रोतृत्वात्। स एष इति तच्छब्देन अव्याकृतशब्दनिर्दिष्टस्य अन्तःप्रविश्य प्रशासितृत्वेन अनुकर्षः क्रियते। ज्ञायते वा न वा? स एष इह प्रविष्टः इत्यत्र अव्याकृतशरीरः यः तद्धेदम् इत्यत्र उक्तः स एव अत्र अनुकृष्यते। तस्यैव अन्तःप्रविश्य प्रशासितत्वम् उच्यते। पश्यन् चक्षुः इत्यत्र नियन्तृत्वम् उच्यते। चक्षुषः यत् कार्यं वर्तते कार्यस्य नियन्ता कः? अयमेव। लोके ग्रामे सर्वेपि कार्यं कुर्वन्ति। ग्रामस्य अधिपतिं सर्वे जनाः वदन्ति अयमेव सर्वं करोति। अयमेव सर्वं करोति वा? अयं न करोति, अन्यद्वारा कारयति। तथापि नियन्तृत्वेन अस्यैव व्यपदेशः वर्तते किल। तथा तत्सृष्ट्वा तदेवानुप्राविशत् अनेन जीवेन आत्मानुप्रविश्य नामरूपे व्याकरवाणी इति सृष्टुः सर्वज्ञस्य परस्य ब्रह्मणा कार्यानुप्रवेश नामरूप व्याकरण प्रसिद्धिः वर्तते। तत्र प्रधानस्यापि स्वकार्यानुप्रवेशः वर्तते किल इति न प्रष्टव्यम्। सृष्टुः सर्वज्ञस्य ब्रह्मणः कार्यानुप्रवेशपूर्वक नामरूप व्याकरण कर्तृत्व प्रसिद्धिः शास्त्रे अधिका। अन्तःप्रविष्टशास्त्राजनानां सर्वात्मा इति नेवनार्थत्वात् अनुप्रवेशस्य। अनुप्रवेशः कुतः क्रियते? अन्तर्यामित्वार्थम्। अनुप्रविश्य कुरुते यत् समीहितम् अच्युतः। इदं वाक्यं तु कुत्र वर्तते? दिव्यसूरिणां विषये वर्तते। तत्र सर्वं कार्यं भगवान् कर्तुं न शक्यते। आழ்वार आचार्याः सन्ति किल, तद्वारा सः करोति इति उच्यते। अनुप्रविश्य कुरुते यत् समीहितम् अच्युतः। तस्य इष्टं सर्वं कथं सः पूरयति? अनुप्रविश्य कुरुते यत् समीहितम् अच्युतः इति। अतः तदेव उच्यते अत्र नियमनार्थत्वात् अनुप्रवेशस्य। तत्र प्रधानस्य एतादृश अन्तःप्रवेशः नास्ति। नियमनार्थ अन्तःप्रवेशः प्रधानस्य नास्ति। यद्यपि स्वकार्ये अनुप्रवेशः प्रधानस्यापि वर्तते व्यापकत्वरूपः। अतः अव्याकृतम् अव्याकृतशरीरं ब्रह्म तन्नामरूपाभ्यां व्याक्रियत तदेव अविभक्तनामरूपं ब्रह्म सर्वज्ञं सत्सङ्कल्पं स्वेनैव विभक्तनामरूपं स्वयमेव व्याक्रियते इत्युच्यते। अन्येन न व्याक्रियते, स्वेनैव स्वयमेव व्याक्रियत इत्युच्यते। तर्हि ईक्षणादयः अस्मिन् पक्षे मुख्याः भवन्ति, भवतां पक्षे ईक्षणादयः गौणाः भवन्ति। अपि च
ब्रह्मशब्दः बृहत्त्वपरः, आत्मशब्दः व्यापकत्वपरः। एतत् सर्वमपि भवतां पक्षापेक्षया अस्माकं पक्षे पुष्कलं। बृहत्त्वं निरतिशयबृहत्त्वं परमात्मनि सम्भवति। तत्र नियमनार्थव्यापित्वम् आत्मत्वं, केवलव्यापित्वं न आत्मत्वं। नियमनार्थव्यापित्वं यद्यपि आप्नोति इत्यात्मा, परन्तु व्याप्तिः किमर्थः? नियमनार्थः। तादृशव्याप्तिः प्रधाने न कथञ्चित् उपपद्यते। अतः ब्रह्मैकारणं जगदिति स्थितम्।